अभूतिमा सिद्धिं च सर्वां निर्णयं मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपयं श्रियम् मनसा कामाकुतिं वाच सत्यमसीमहि पशूनां रूपमन्तस्य मयि संश्रियतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमम् श्रियं वास मे कुले मात्रं पद्ममालिन् आपश्यन्तु सिन्धानि वीतवश मे गृहे नीच देवी मात्रं श्रियं वासं मे कुले आद्रां पुष्कणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह आद्राव्य कर्णीं यष्टिं सुवर्णां हेमालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह राम आवह जातवेदो लक्ष्मीमपरगामिनीं यस्यां हिरण्यं प्रभूतिं गावो दास्यो स्वानदेह पुरुषाणं यः शुचिप्रतो भूत्वा जुहुयादात्मन्वहं सूक्तम्।